तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान् तस्य संजनयन् हर्षम् कुरु वृद्धः पितामहः सिंहनादम् विनद्योचैः शङ्खम् दद्मौ प्रतापवान्